मुनित्रयं नमस्कृत्य तदुक्ति परिभाव्य च व्याकरणसिद्धान्तकौमुदीयं विरच्यते। गतपाठान्ते यूष शब्दस्य प्रक्रिया दृष्टा। तत्र विभाषानिश्योः इत्यनेन सप्तम्याम् एकवचने यूष्णी यूषणी इति रूपद्वयं भवति इति दृष्टम्। अग्रे पद्दन्नोमास् इति सूत्रे प्रभृतिग्रहणं प्रकारार्थम्। पद्दन्नोमास् इति सूत्रे अन्तिमं पदं प्रभृतिषु इति। पद्दन्नोमास् ह्रन् निशसन् यूषन् दोषन् यकन् छकन् नुदन्नासन् छस् प्रभृतिषु इति पदं वर्तते। तस्य सूत्रस्य एव उदाहरणानि एतावता दृष्टानि। तस्मिन् सूत्रे प्रभृतिग्रहणं किमर्थं कृतं, तस्य किं प्रयोजनम् इति इदानीं विचार्यते। प्रभृतिग्रहणं प्रकारार्थं। प्रकारः सादृश्यम्। एवञ्च शसादौ प्रत्यये विकल्पेन आदेशाः भवन्ति इत्युक्तं। प्रभृतिग्रहणात् अन्यत्रापि ते आदेशाः भवन्ति। शसादौ एव इति न, अन्यत्रापि यदि शिष्टप्रयोगः वर्तते तर्हि तत्रापि पदादयः आदेशाः भवितुमर्हन्ति इति प्रभृतिग्रहणेन लभ्यते। किम् उदाहरणम् इति चेत् तत्र उदाहरणं प्रदर्श्यते। तथा च औङः श्याम् अपि दोषन्नादेशः। दोष शब्दस्य दोषन् इति आदेशः विधीयते तेनैव सूत्रेण। तत्र शसादौ एव उक्तं, किन्तु प्रभृतिग्रहणात् अन्यत्रापि आदेशः भवति। उदाहरणार्थम् औङः श्याम्, औङः औ औट् अनयोः स्थाने शी इति आदेशः भवति नपुंसकलिङ्गे, तदेव औङः श्याम् इति उक्तम्। एवञ्च शी इत्यादेशे कृते दोषन्नादेशः भवति। उदाहरणं भाष्यकारेणेव दर्शितमस्ति। किम् उदाहरणम्? अतः एव भाष्ये ककुद्दोषणी इति उदाहृतः। ककुद्दोषणी इति प्रयोगः भाष्यकारैः कृतः। तत्र ककुद् दोषणी इति द्विवचनं, नपुंसकलिङ्गस्य द्विवचनम्। अत्र दोषन् इति आदेशः कृतः। दोषन् ई दोषणी नत्वं दोषणी। एवञ्च शसादौ एव अयम् आदेशः इति उच्यते तर्हि अत्र आदेशः अपि न स्यात्, अयं भाष्यप्रयोगः अपि न सङ्गच्छेत। किन्तु प्रभृतिग्रहणात् अन्यत्रापि एते आदेशाः भवन्ति, अतः ककुद्दोषणी इत्यादि प्रयोगाः सिद्ध्यन्ति। तेन पदङ्घ्रिश्चरणोस्त्रियाम् स्वान्तं हृन्मानसं मनः इत्यादि च सङ्गच्छते। कोशे पदङ्घ्रि चरणः अस्त्रियाम् इति प्रयोगः अस्ति। अर्थात् पादशब्दः यथा वर्तते एवं पदशब्दः अपि अस्ति। पद अङ्घ्रि चरणः एते सर्वेपि शब्दाः सन्ति इति कोशकारेण उच्यते। अत्र शसादौ न, प्रथमा भक्ति एकवचनमेव पद। पदौ पदः, पदं पदौ पदः इति शब्दः अस्ति इति कोशे प्रदर्श्यते। एवञ्च प्रभृतिग्रहणेन इदमपि सिद्ध्यति। अन्यत्रापि एते आदेशाः भवन्ति इत्यतः कोशकारेण उक्तमपि समीचीनमेव। अतः अर्थात् सुप्रत्यये परे औप्रत्यये परेपि पदादेशः भवति शिष्टप्रयोगस्य विद्यमानत्वात्। एवं स्वान्तं हृन्मानसं मनः इत्यपि अस्ति अमरकोशे। तत्र हृत् इति आदेशः, हृदयशब्दस्य हृदादेशः
शसादो भवति इत्युक्तं प्रभृतिग्रहणेन अन्यत्रापि भवति अतः प्रथमाविभक्तौ एकवचनेपि हृत् इति आदेशः भवति अर्थात् हृत् शब्दः अस्ति इति कोशकारेण दर्शितं स्वान्तं हृत् मानसं मनः एते सर्वेपि पर्यायशब्दाः इति अत्र हृदयशब्दस्य शसादौ केवलं न प्रथमाविभक्तौ अपि हृदादेशः अस्ति अतः एव हृत् हृदौ हृदः इति रूपं सिद्ध्यति एवञ्च इदं सर्वं प्रभृतिग्रहणेन एतानि सर्वाण्यपि रूपाणि सिद्ध्यन्ति एवम् आसन्यं प्राणमूचुः इति प्रयोगः वर्तते अत्र आस्य शब्दस्य आसन् आदेशः तस्मात् य इति कश्चन प्रत्ययः अत्र य प्रत्ययः शसादौ नास्ति अयम् अन्यः कश्चन प्रत्ययः तद्धितप्रत्ययः किन्तु प्रभृतिग्रहणेन अत्रापि आसन्नादेशः भवति तस्मात् आसन्यम् इति प्रयोगः अपि सिद्ध्यति एवम् एतादृश शिष्टप्रयोगाः प्रभृतिग्रहणेन सिद्ध्यन्ति अत्र आस्ये भवः आसन्यः प्राणम् आसन्यं मूचुः प्राणः आस्ये भवः इति वदन्ति इत्यर्थः अत्र आस्ये भवः इत्यर्थे य प्रत्ययः शसादौ नास्ति चेदपि आस्य शब्दस्य आसन्नादेशः भवति एवं दोष शब्दः वर्तते बाहुः इत्यर्थे तत्र दोष इत्यस्य दोषन् इति आदेशः वर्तते ककुद्दोषणी इति प्रयोगः भाष्यकारैः कृतः बाहुः इत्यर्थे दोष शब्दः दोषणी इति तस्य नपुंसकलिङ्गे द्विवचनं दोष शब्दस्य नपुंसकत्वम् अतः एव भाष्यात् भाष्यकारेण ककुद्दोषणी इति प्रयोगः कृतः इत्यतः दोष शब्दः नपुंसकलिङ्गे अस्ति इत्यपि ज्ञायते वस्तुतः अयं पुल्लिङ्गे अस्ति भाष्यकारस्य प्रयोगेण अयं शब्दः नपुंसकलिङ्गे अपि अस्ति इति ज्ञायते तेन किं दक्षिणं दोर्निशाचरः इति सङ्गच्छते दक्षिणं दोर्निशाचरः इति रघुवंशस्य प्रयोगः तत्र दोः इति प्रयुक्तमस्ति दोः इति दोष शब्दस्य एव रूपम् एवञ्च दोष शब्दस्य दोष दक्षिणं दोः इति खलु अस्ति तत्र दोः इति दोष शब्दस्य द्वितीया विभक्तिः एकवचनं नपुंसकलिङ्गे नपुंसकलिङ्गे किं भवति प्रत्ययस्य लोपः भवति अतः प्रत्ययः नास्ति दोष तत्र विसर्गः भवति अतः दोः इति रूपं सिद्ध्यति यदि पुल्लिङ्गे केवलं दोष शब्दः अस्ति इति स्वीक्रियते तर्हि कालिदासस्य अयं प्रयोगः असमीचीनः इति वक्तव्यं स्यात् किमर्थं पुल्लिङ्गे दोषम् इति रूपं दोष अम् इति द्वितीयाविभक्ति एकवचनप्रत्ययः दोष अम् दोषम् इति प्रयोगः स्यात् किन्तु कालिदासेन दोः इति प्रयोगः कृतः अयं प्रयोगः समीचीनः एव भाष्यकारस्य प्रयोगेण ककुद्दोषणी इति प्रयोगेण दोष शब्दः नपुंसकलिङ्गेऽप्यस्ति इति ज्ञायते अग्रे भुजबाहु प्रवेष्टो दोः इति साहचर्यात् पुंस्त्वमपि इदं कोशस्य वाक्यं भुज बाहु प्रवेष्टः दोः भुजार्थे अयं शब्दः वर्तते अत्र पुल्लिङ्गशब्दैः सह पाठात् दोष शब्दः पुल्लिङ्गेऽपि अस्ति इति ज्ञायते साहचर्यात् इत्युक्तं भुजबाहु प्रवेष्टो दोः इति साहचर्यात्
एवञ्च पुल्लिङ्गशब्दसाहचर्यात् दोषशब्दः पुल्लिङ्गेऽप्यस्ति इति ज्ञायते। दोषं तस्य तथाविधस्य भजतः इति पुल्लिङ्गप्रयोगः अपि कृतः वर्तते। इदं श्रीहर्षस्य वाक्यं। दोषं तस्य तथाविधस्य भजतः। अत्र दोषम् इति प्रयोगः कृतः। दोषम् इत्यपि द्वितीयाभक्तेः रूपं, किन्तु पुल्लिङ्गदोषशब्दस्य रूपं। दोः इति नपुंसकलिङ्गदोषशब्दस्य, दोषम् इति पुल्लिङ्गदोषशब्दस्य। अयं शब्दः पुल्लिङ्गेऽप्यस्ति नपुंसकलिङ्गेऽप्यस्ति इति चर्चितं। पुनश्च प्रभृतिग्रहणात् एते आदेशाः अन्यत्रापि भवितुमर्हन्ति। यदि शिष्टप्रयोगः दृश्यते तर्हि अन्यत्रापि पदाद्यादेशाः भवितुमर्हन्ति इत्युक्तम्। अस्तु, अग्रिमः शब्दः अकारान्तः पुल्लिङ्गः द्व्यह्नः शब्दः। द्वयोः अह्नोः भवः द्व्यह्नः कार्यक्रमः इति प्रयोगः शक्यते। द्वयोः अह्नोः भवः द्व्यह्नः। अत्र अन्यत्र आरम्भे कोऽपि विशेषः नास्ति। द्व्यह्नः, द्व्यह्नौ, द्व्यह्नाः, द्व्यह्नं, द्व्यह्नौ, द्व्यह्नान् अत्र विशेषः नास्ति। सप्तम्याम् एकवचने विशेषः वर्तते, तदर्थं सूत्रमस्ति। संख्या वि साय पूर्वस्य अह्नस्य अहन् अन्यतरस्यां ङौ इति सूत्रम्। एवञ्च संख्या पूर्वस्य, वि पूर्वस्य, वि इति उपसर्गः, साय पूर्वस्य, अह्नस्य अहन्नादेशः भवति। अह्नशब्दस्य अहन् इति आदेशः विकल्पेन भवति। ङौ, ङौ ङि इति सप्तम्येकवचनप्रत्ययः। तस्मिन् परे, सप्तम्येकवचनप्रत्यये परे संख्यापूर्वस्य, विपूर्वस्य, सायपूर्वस्य अह्नस्य अहन्नादेशः विकल्पेन भवति इति सूत्रार्थः। उदाहरणं दीयते। द्व्यह्नः शब्दः संख्यापूर्वः, द्वि अह्न इत्यस्ति। संख्यापूर्वः अह्नः शब्दः अस्ति, अतः सप्तम्यां विकल्पेन अहन्नादेशः। अहन्नादेशे कृते किं भवति? द्व्यहन् इति प्रातिपदिकम्। अहन्नादेशे कृते द्व्यहन्, द्व्यहन् इ। इदानीम् अत्र अन् इत्यस्ति अङ्गे। पूर्वम् अस्माभिः यूषन् शब्दस्य सप्तम्यां रूपद्वयं कृतं, यूष्णी यूषणी इति। अत्र अकारस्य लोपः विकल्पेन भवति इत्युक्तम्। तथा अत्रापि अन् इत्यस्ति इति कारणेन अकारस्य लोपः विकल्पेन भवति। विभाषा ङिष्योः इति सूत्रं पूर्वं पठितं। राज्ञी राजनी, तत्रापि रूपद्वयं भवति। राजशब्दस्य, राजन् शब्दस्य सप्तम्यां एकवचने। एवम् अत्रापि अकारस्य लोपे द्व्यह्नि, तो द्व्यह्नि इति द्व्यह्नि इति एकं रूपं। द्व्यह्नि द्व्यह्नि इति रूपम्। यदि अकारस्य लोपः न भवति तर्हि द्व्यहनि इति द्वितीयं रूपम्। द्व्यहनि इति रूपम्। अहन्नादेशः विकल्पेन अहन्नादेशः एव न भवति चेत् तदा रामशब्दवत् रूपं भवति। अतः द्व्यह्न इ द्व्यह्ने इति तृतीयं रूपम्। द्व्यह्न इ द्व्यह्ने गुणसन्धि रामे इतिवत्।
एवं त्रीणि रूपाणि भवन्ति तदेव दर्शितमत्र द्व्यह्नि द्व्यहनि द्व्यह्ने इति त्रीणि रूपाणि सप्तम्याम् एकवचने केवलम् अन्यत्र रामशब्दवदेव इदं संख्यापूर्वस्य उदाहरणं विपूर्वस्य उदाहरणं विगतम् अहः व्यह्नः व्यह्न शब्दः अकारान्तः पुल्लिङ्गः सप्तम्याम् एकवचने रूपत्रयं भवति व्यह्नि अहन्नादेशः अकारस्य लोपः व्यहनि अहन्नादेशः लोपः नास्ति व्यह्ने अहन्नादेशः एव न भवति गुणः एवं रूपत्रयम् संख्या वि साय इति वर्तते सायपूर्वस्य उदाहरणं सायाह्नः शब्दः अह्नः सायः अह्नः अन्तिमः भागः इत्यर्थः सायङ्कालः सायाह्नः शब्दः अकारान्तः सप्तम्याम् अत्रापि रूपत्रयं सायाह्नि इति अहन्नादेशः अकारस्य लोपः सायाह्नि अहनादेशः भवति अकारस्य लोपः नास्ति चेत् सायाह्नि गुणे सायाह्ने इति रूपत्रयम् अस्तु अन्यत्र विशेषः नास्ति एतेषां त्रयाणाम् इत्येवम् अकारान्तशब्दाः समाप्ताः इति अदन्ताः अकारान्तः ह्रस्वकारान्त पुल्लिङ्गशब्दाः समाप्ताः आदौ रामशब्दः दृष्टः ततः सर्वनाम शब्दाः दृष्टाः सर्व विश्व उभ इत्यादयः ततः निर्जर शब्दस्य प्रक्रिया दृष्टा तत्समाप्य पाद इत्यादि शब्दाः यत्र पदाद्यादेशाः भवन्ति तेषां प्रक्रिया दृष्टा अन्ते एते त्रयः शब्दाः द्व्यह्न व्यह्न सायाह्न शब्दाः सप्तम्यां विशेषः अस्ति इत्युक्तम् इत्येवम् अदन्ताः इतः परम् आकारान्तपुल्लिङ्गशब्दाः तत्र प्रथमः शब्दः विश्वपा शब्दः आकारान्तः पुल्लिङ्गः विश्वपा शब्दः विश्वं पाति रक्षति इति विश्वपा पा रक्षणे इति धातुः तस्मात् कृत् प्रत्ययः कश्चन कृतः अस्ति तस्य लोपः भवति विश्वपा इति प्रातिपदिकम् प्रथमा विभक्तौ एकवचने सु प्रत्ययः विश्वपा सु सु इत्यवशिष्यते सकारस्य ऋत्वं विसर्गः विश्वपाः रेफः विसर्गः विश्वपाः अस्तु ततः द्विवचनं विश्वपा औ इदानीं प्रथमयोः पूर्वसवर्णः इति सूत्रं वर्तते प्रथम द्वितीययोः वचि परे पूर्वसवर्णदीर्घः एकादेशः भवति इति रामशब्दे तत् सूत्रं न प्रवृत्तं किमर्थं तस्य अपवादः आसीत् नादिचि अवर्णात् इचि परे पूर्वसवर्णदीर्घः न भवति इति अन्योपि अपवादः तस्य सूत्रस्य वर्तते तद् अत्र दर्शितं दीर्घात् जसि च इदमपि अपवादसूत्रं दीर्घात् जसि इचि च परे पूर्वसवर्णदीर्घः न स्यात् जस् इति प्रत्ययः सुवौ जस् इच्छति प्रत्याहारः अकारं विहाय अन्ये वर्णाः स्वरवर्णाः इच् प्रत्याहारे अन्तर्भवन्ति दीर्घात् जसि इचि च परे पूर्वसवर्णदीर्घः न भवति तत्र विश्वपा दीर्घः वर्तते दीर्घात् औकारः अस्ति अयम् इच् प्रत्याहारे अन्तर्भवति दीर्घात् इचि परे अत्र पूर्वसवर्णदीर्घः न प्रवर्तते तस्मात् वृद्धिसन्धिः विश्वपौ
विश्वपौ। एवं बहुवचने विश्वपा जस् विश्वपा अस् तत्रापि प्रथमयोः पूर्वसवर्णः इति सूत्रेण पूर्वसवर्णदीर्घे प्राप्ते दीर्घा जसि च इत्यनेन निषेधः। दीर्घात् जसि परे पूर्वसवर्णदीर्घः नास्ति, अतः अकस्सवर्णे दीर्घः इत्यनेन सवर्णदीर्घसन्धौ विश्वपाः इति रूपम्। अत्र कश्चन प्रश्नः, इदं सूत्रं किमर्थं दीर्घात् जसि च इति? रामशब्दे नादिचि इति सूत्रं पठितमस्ति। अवर्णात् इचि परे पूर्वसवर्णदीर्घः न भवति इति। अवर्णः इत्यनेन ह्रस्वस्य दीर्घस्य च ग्रहणं भवत्येव। तेनैव सूत्रेण अत्रापि पूर्वसवर्णदीर्घः न भवति। अवर्णात् इचि परे पूर्वसवर्णदीर्घः नास्ति इति द्विवचने वक्तुं शक्यते। विश्वपा औ इति स्थिते नादिचि इत्यनेन एव पूर्वसवर्णदीर्घः न भवति इति वक्तुं शक्यते। अतः दीर्घाजसि च इति सूत्रं किमर्थम्? इदं तस्य उदाहरणं भवितुं नार्हति। सूत्रं नास्ति चेदपि वृद्धिसन्धिः सिद्ध्यति नादिचि इति उक्तत्वात्। पुनश्च विश्वपा जस् विश्वपाः इत्यत्र अत्र जसि परे पूर्वसवर्णदीर्घः न इत्युक्तं, तदर्थमपि सूत्रं नापेक्षितं। किमर्थं? पूर्वसवर्णदीर्घः क्रियते चेदपि विश्वपाः इत्येव रूपम्। सवर्णदीर्घसन्धिश्चेदपि विश्वपाः इत्येव, जसि पूर्वसवर्णदीर्घः क्रियते चेदपि विश्वपाः इत्येव। एवञ्च इदं सूत्रं किमर्थं? जसि अपि इदं सूत्रं नापेक्षितम्, इष्टमेव रूपं सिद्ध्यति। इचि परे अपि विश्वपा औ इत्यत्रापि पूर्वसवर्णदीर्घ निवृत्त्यर्थम् इदं सूत्रं नापेक्षितं। नादिचि इत्यनेनैव पूर्वसवर्णदीर्घस्य निवृत्तिः वक्तुं शक्यते। अतः सूत्रं मास्तु इति प्राप्ते उच्यते यद्यपि इह औङि औङि औ प्रत्यये परे नादिचि इत्येव सिद्धं। नादिचि इत्येव पूर्वसवर्णदीर्घनिषेधः सिद्धः। जसि तु सत्यपि पूर्वसवर्णदीर्घे क्षतिर्नास्ति, पूर्वसवर्णदीर्घे कृतेपि इष्टमेव रूपं सिद्ध्यति, तथापि किमर्थं सूत्रं? गौर्यौ गौर्यः इत्याद्यर्थं सूत्रम् इहापि न्याय्यत्वात् उपन्यस्तम्। एवञ्च विश्वपाशब्दः अपूर्वम् उदाहरणं न अस्य सूत्रस्य। तर्हि किम् अपूर्वम् उदाहरणं? गौरी शब्दः। गौरी औ इति स्थिते अत्र दीर्घः वर्तते गौरी औ। यदि इदं सूत्रं नास्ति दीर्घाजसि च इति, तर्हि अत्रापि पूर्वसवर्णदीर्घः प्राप्येत। अत्र नादिचि इत्यनेन निषेधः इति वक्तुं न शक्यते। किमर्थम्? अवर्णादिचि इत्युक्तम्। अत्र तु ईकारः अस्ति, अतः नादिचि इत्यनेन निषेधः न सिद्ध्यति। तस्मात् दीर्घात् जसि च इति सूत्रम् अपेक्षितम्। अतः दीर्घः वर्तते, तस्मात् इचि परे पूर्वसवर्णदीर्घः न भवति। एवञ्च यण् सन्धिः गौर्यौ। एवं बहुवचने जसि अपि यण् सन्धिः गौर्यः। एवञ्च विश्वपा शब्दः दीर्घाजसि च इत्यस्य पूर्वम् उदाहरणं न, किन्तु गौरी शब्दः उदाहरणं। तदर्थम् इदं सूत्रम् अपेक्षितम्। अत्रापि आकारान्तः अयं शब्दः अर्थात् दीर्घः वर्तते इति कारणात् अत्रैव उपन्यस्तम्। इदमपि तस्य लक्ष्यमेव। अपूर्वम् उदाहरणं न स्यात्, किन्तु लक्ष्यमेव, अतः अत्रैव उपन्यस्तम्। तथापि एवञ्च गौर्यौ गौर्यः इत्याद्यर्थं सूत्रम् इहापि न्याय्यत्वात् उपन्यस्तम्। अस्तु। एवञ्च विश्वपा शब्दस्य प्रथमा विभक्तिरूपाणि साधितानि विश्वपाः, विश्वपौ, विश्वपाः। एकवचने बहुवचने च समानं रूपम्। अग्रे तत्र सम्यक् न दृश्यते। द्वितीया विभक्तिः विश्वपा अं विश्वपां, विश्वपा औ विश्वपौ। द्वितीया विभक्तिः बहुवचनं विश्वपा
अस् द्वितीया विभक्तिः बहुवचनम् इति स्थिते अत्र भसंज्ञा अस्ति सर्वनामस्थानप्रत्ययः समाप्ताः इदानीं शस् प्रत्यये परे भसंज्ञा वर्तते भसंज्ञा निमित्तकम् एकं कार्यमस्ति आतो धातोः इति अग्रिमं सूत्रम् इदं भसंज्ञामाश्रित्य प्रवर्तते ह्यः चर्चा कृता भसंज्ञा सर्वनामस्थानसंज्ञा पदसंज्ञा एताः संज्ञाः आश्रित्य सूत्राणि प्रवर्तन्ते अत्र भसंज्ञामाश्रित्य इदं सूत्रमस्ति कः अर्थः आकारान्तः यः धातुः तदन्तस्य भस्य अङ्गस्य लोपः स्यात् विश्वपा इत्यत्र पा इति आकारान्तः धातुः तदन्तः शब्दः कः तदन्तम् अङ्गं किं विश्वपा इति तस्य भसंज्ञा वर्तते एवञ्च आकारान्तः यः धातुः पा तदन्तस्य भस्य अङ्गस्य अर्थात् अत्र विश्वपा इत्यस्य लोपः भवति लोपः कस्य भवति अलोन्त्यस्य इत्यनेन अन्त्यस्य वर्णस्य एव लोपः भवति अतः आकारस्य अन्त्यस्य लोपे विश्वप् इति वशिष्यते विश्वप् अस् विश्वपः इति रूपम् अस्तु एवञ्च यत्र यत्र भसंज्ञा अस्ति अर्थात् अजादो प्रत्यये परे भसंज्ञा भवति सर्वत्रापि अनेन आतो धातोः इत्यनेन आकारस्य लोपः भवति रूपाणि इदानीं द्वितीयाविभक्तेः किं जातं विश्वपां विश्वपौ विश्वपः तृतीयाविभक्तिः टा प्रत्ययः अतः विश्वपा विश्वपाभ्याम् अत्र किमपि न भवति विश्वपाभिः विश्वपे चतुर्थी विश्वपाभ्यां विश्वपाभ्यः पंचमी विश्वपा अस् भसंज्ञास्ति अतः आकारस्य लोपः विश्वपः विश्वपाभ्यां विश्वपाभ्यः षष्ठी विश्वपः विश्वपोः भसंज्ञास्ति आकारस्य लोपः विश्वपोः षष्ठी बहुवचनं विश्वपाम् अत्रापि आकारस्य लोपः सप्तमी विश्वपा ई आकारस्य लोपः विश्वपि विश्वपोः विश्वपासु अत्र कोऽपि विशेषः नास्ति बहुवचने विश्वपासु एवञ्च विश्वपाः विश्वपौ विश्वपाः हे विश्वपाः अत्रापि विशेषः नास्ति संबोधने हे विश्वपाः हे विश्वपौ हे विश्वपाः विश्वपां विश्वपौ एतावत्पर्यन्तं सर्वनामस्थानम् इतः परं भसंज्ञा द्वितीयाविभक्तौ विश्वपां विश्वपौ विश्वपः इतः परं यत्र भसंज्ञा अस्ति तत्र आकारस्य लोपः विश्वपा विश्वपाभ्यां विश्वपाभिः विश्वपे विश्वपाभ्यां विश्वपाभ्यः विश्वपः विश्वपाभ्यां विश्वपाभ्यः विश्वपः विश्वपोः विश्वपां विश्वपि विश्वपोः विश्वपासु एवं शङ्खध्मादयः शङ्खध्मा शब्दः शङ्खं धमति इति शङ्खध्मा आकारान्तः पुल्लिङ्गः शङ्खध्मा शब्दः तस्यापि प्रक्रिया एवमेव शङ्खध्माः शङ्खध्मौ शङ्खध्माः द्वितीयाविभक्तौ शङ्खध्मां शङ्खध्मौ शङ्खध्मः अग्रे शङ्खध्मा शङ्खध्माभ्यां शङ्खध्माभिः इत्यादि एवं सोमं पिबति इति सोमपाः आकारान्तः पुल्लिङ्गः सोमपा शब्दः तस्यापि एवमेव प्रक्रिया अस्तु अग्रे आकारान्तः पुल्लिङ्गः हाहा शब्दः हाहा हूः शैवमाद्याः गन्धर्वास्दिवौकसाम् इति अमरः गन्धर्वस्य नाम हाहा इति स्वर्गलोके विद्यमानः कश्चन गन्धर्वः हाहा इति आकारान्तः पुल्लिङ्गः शब्दः
अत्रापि हा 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 हौ हा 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 हौ बहुवचने अत्र धातुः नास्ति आतो धातोः इत्यत्र आकारान्तः यः धातुः इत्युक्तम् धातुश्चेत् आकारस्य लोपः भवति अत्र इदं धातोः रूपं न अव्युत्पन्नं प्रातिपदिकमिदम् अतः अत्र आकारस्य लोपः न भवति तस्मात् किं भवेत् हा हा अस् रामशब्दवत् प्रक्रिया कर्तव्या प्रथमयोः पूर्वसवर्णः हा हास् ततः तस्मात् छसो नः पुंसि इति रामशब्दे कृतं तेन सकारस्य स्थाने नकारः हा हान् रामान् इत्यत्र यथा तद्वदेव तृतीया भक्ति एकवचनं टा आ इति प्रत्ययः हा हा आ सवर्णदीर्घसन्धिः हा हा तृतीया विभक्तिः हा हाभ्यां हा हाभिः चतुर्थी ङे इति प्रत्ययः हा हा ए वृद्धिसन्धिः हा है हा है हा हाभ्यां हा हाभ्यः पंचमी हा हा अस् सवर्णदीर्घसन्धिः हा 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 हाभ्यां हा हाभ्यः षष्ठी पुनः हा हा ओस् वृद्धिसन्धिः हा हौः हा हौः हा हां षष्ठी बहुवचनं सप्तमी हा ई गुणसन्धिः हा हे हा हौः हा हासु इति रूपाणि अस्तु तत्र प्रधानानि रूपाणि पुस्तके एव सन्ति टा सवर्णदीर्घः हा हा ङे वृद्धिः हा है ङसि ङसोः दीर्घः हा हा ओसि वृद्धिः हा हौः ङौ आद्गुणः हा हे एतावन्ति रूपाणि पुस्तके एव दत्तानि सन्ति अन्यानि अस्माभिः चिन्तनीयानि शेषं विश्वपावत् अन्यानि रूपाणि विश्वपाशब्दस्य रूपाणि इव विश्वपाभ्यां हा हाभ्याम् इत्यादि अग्रे अत्र आतो धातोः इति उपन्यस्तम् उक्तम् इत्यर्थः उपन्यस्तम् इति पदस्य उक्तं निरूपितम् इत्यर्थः प्रश्नः कृतः उपन्यस्तम् इत्यस्य कः अर्थः इति अस्तु अग्रे आतो धातोः इत्यत्र योगविभागः क्रियते योगः सूत्रं सूत्रस्य विभागः आतः इति एकं सूत्रं धातोः इत्यपरं सूत्रं धातोः इत्यत्र आतः इति अनुवर्तते तस्य सूत्रस्य अर्थः लिखितः अस्ति आकारान्तः यः धातुः इत्यादि किन्तु आतः इति यत् सूत्रमस्ति तस्य कः अर्थः इति चेत् आकारस्य लोपः भवति इत्यर्थः भस्य अङ्गस्य आकारस्य लोपः भवति आकारान्तस्य धातोः इति न केवलम् आकारस्य लोपः किमर्थम् एवं स्वीक्रियते इति चेत् क्वचित् आकारस्य लोपः इष्टः धातुः न चेदपि आकारस्य लोपः भवेत् तदर्थं योगविभागः आश्रियते अतः उच्यते आतः इति योगविभागात् अधातोः अपि आकारलोपः क्वचित् अधातोः धातुः न चेदपि आकारस्य लोपः क्वचित् भवति क्वचित् यत्र शिष्टप्रयोगः वर्तते तत्रैव किम् उदाहरणम् आकारान्तः पुल्लिङ्गः क्त्वा शब्दः क्त्वा इति प्रत्ययः अस्ति स एव अत्र क्त्वा शब्दः क्त्वाः क्त्वौ क्त्वाः क्त्वां क्त्वौ क्त्वः द्वितीयाभक्तौ बहुवचने तृतीया विश्वपावत् क्त्वा क्त्वाभ्यां क्त्वाभिः क्त्वे क्त्वाभ्यां क्त्वाभ्यः इत्यादि एवं स्ना इति कश्चन प्रत्ययः अस्ति व्याकरणे स्ना प्रत्ययस्यापि एवमेव प्रक्रिया आकारान्तः पुल्लिङ्गः स्ना शब्दः
स्नाह स्नौ स्नाह स्नां स्नौ स्नः अत्र आकारस्य लोपः भवति। एवं आतः इति योगविभागात् अर्थात् सूत्रविभागात् अथातोः अपि आकारलोपः क्वचित् भवति इति स्वीकृतम्। इति आकारान्तशब्दाः समाप्ताः। इतः परम् इकारान्तपुल्लिङ्गशब्दाः। तत्र प्रथमः शब्दः हरिशब्दः, इकारान्तः पुल्लिङ्गः हरिशब्दः। पंच हरि स जुषोर्होतरुत्वं विसर्गः हरिः। अस्तु, तः हरि औ अत्र प्रथमयोः पूर्वसवर्णदीर्घः प्रवर्तते। पूर्वः वर्णः इकारः, तस्य दीर्घः ईकारः। ईकारः एव द्वयोः वर्णयोः स्थाने आदेश्यते, अर्थात् इकारस्य औकारस्य च स्थाने ईकारादेशः भवति। अतः हरि इति रूपम्। प्रथमयोः पूर्वसवर्णः इत्यनेन पूर्वसवर्णदीर्घः। अस्तु, हरिः हरि बहुवचनं हरि अस हरि अस् इति स्थिते अग्रिमं सूत्रम्। अत्र हरिः प्रथमयोः पूर्वसवर्णः हरि प्रक्रिया लिखिता अस्ति। जसि च बहुवचने ह्रस्वान्तस्य अङ्गस्य गुणः स्यात् जसि परे। हरि इति ह्रस्वान्तम् अङ्गं, तस्मात् जस् प्रत्ययः वर्तते। अतः ह्रस्वान्तस्य अङ्गस्य गुणः भवति। गुणो नाम इकारस्य स्थाने गुणवर्णः एकारः आदिश्यते। अदें गुणः अ ए ओ त्रयः गुणवर्णाः, इकारस्य अन्तरतमः वर्णः एकारः, अतः एकारादेशः भवति। हरे अस इदानीम् एचोयवायावः इत्यनेन एकारस्य स्थाने अयादेशः हरय अस हरयः। अस्तु, गुणः ततः एचोयवायावः। ततः संबोधनं हरि सु स इति वशिष्यते। हरि स इति स्थिते अग्रिमं सूत्रं ह्रस्वस्य गुणः। ह्रस्वस्य गुणः स्यात् संबुद्धौ। संबुद्धिः इति संबोधनप्रथमायाः संज्ञा, एकवचनप्रत्ययस्य संबुद्धिः इति संज्ञा। द्विवचनस्य बहुवचनस्य च नास्ति। अतः एकवचनप्रत्यये परे ह्रस्वस्य गुणः भवति। हरि ह्रस्वः वर्तते, तस्य गुणे हरे इति रूपं हरे स। इदानीं पूर्वमेकं सूत्रं पठितमासीत्। एङ् ह्रस्वात् संबुद्धेः। एङन्तात् ह्रस्वान्ताच्च अङ्गात् हल्लुप्यते संबुद्धेः चेत्। रामशब्दे ह्रस्वान्तस्य उदाहरणं प्राप्तम्, अत्र एङन्तस्य उदाहरणं। हरे एकारः अन्ते वर्तते, एङन्तः शब्दः, अतः प्रत्ययस्य लोपः, संबुद्धेः लोपः, अतः हे हरे इति रूपम्। हे हरे, हे हरि विशेषः नास्ति, हे हरयः गुणः एचोयवायावः। द्वितीया भक्तिः एकवचनं हरि अम्, अत्र विशेषः नास्ति, रामशब्दवत् एव। अमि पूर्वः इत्यनेन
पूर्वरूपं हरि अम् अमि पूर्वः हरिं हरि औ हरि पुनः हरिं हरि हरीन् अत्रापि रामशब्दवदेव प्रक्रिया अर्थात् हरि अस् प्रथमयोः पूर्वसवर्णः इत्यनेन पूर्वसवर्णदीर्घः हरीस् ततः तस्मात् चसोनः पुंसि इत्यनेन सकारस्य स्थाने नकारादेशः हरीन् अस्तु अग्रे तृतीया भक्तिः एकवचनं हरि टा हरि आ इति स्थिते इदानीम् अग्रिमं सूत्रं शेषो घि असखि शेषो घ्यसखि इति सूत्रम् इदं संज्ञासूत्रमस्ति घि इति काचित् संज्ञा विधीयते कः अर्थः अनदीसंज्ञौ ह्रस्वौ यौ इवर्णो वर्णौ तदन्तं सखिवर्जं घिसंज्ञं स्यात् अनदीसंज्ञौ इदं सूत्रं नदीसंज्ञाविधायकात् सूत्रात् परं वर्तते नदीसंज्ञाविधायकं सूत्रं वयम् अग्रे पठामः तदा एव तद्विषये वदिष्यामि ततः परम् इदं सूत्रमस्ति अतः एव अत्र शेषः इति पदं प्रयुक्तं यस्य नदीसंज्ञा नास्ति तस्यैव घिसंज्ञा भवति अतः एव शेषः अवशिष्टः एव घिसंज्ञां प्राप्नोति अतः वृत्तौ किं लिखितमस्ति अनदीसंज्ञौ नदीसंज्ञा यस्य नास्ति अनदीसंज्ञौ ह्रस्वौ यौ इवर्णो वर्णौ ह्रस्वः इवर्णः अथवा ह्रस्वः उवर्णः तदन्तस्य घिसंज्ञा भवति नदीसंज्ञा न भवेत् तादृश ह्रस्व इवर्णान्तस्य ह्रस्वोवर्णान्तस्य घिसंज्ञा भवति किन्तु असखि सखि शब्दस्य घिसंज्ञा नास्ति सखि शब्दं विहाय सखि शब्दः अपि ह्रस्वैकारान्तः तस्य नदीसंज्ञा नास्ति तथापि घिसंज्ञा अपि न भवति इति अस्य सखि शब्दस्य विशेषः इदानीं हरिशब्दः वर्तते हरिशब्दस्य नदीसंज्ञा न भवति ह्रस्व इकारान्तः शब्दः अयम् अतः हरिशब्दस्य घिसंज्ञा अस्ति घिसंज्ञा वर्तते चेत् घिसंज्ञानिमित्तकानि कानिचन कार्याणि इतः परं निरूप्यन्ते तानि कार्याणि हरिशब्दस्य हरिशब्देपि प्रवर्तन्ते अत्र शेषः किम् इति प्रश्नः कृतः शेषः इत्यस्य अनदीसंज्ञौ इति विवरणं यस्य नदीसंज्ञा अस्ति तस्य घिसंज्ञा न भवति उदाहरणार्थं मतिशब्दः ह्रस्वेकारान्तः मतिशब्दः किन्तु तस्य नदीसंज्ञा अस्ति कथं नदीसंज्ञा केन सूत्रेण इदं सर्वम् अग्रे ज्ञायते किन्तु नदीसंज्ञा अस्ति अतः घिसंज्ञा न भवति एवञ्च रूपं भिद्यते मतिशब्दस्य प्रक्रियायां हरिशब्दस्य प्रक्रियायां च कश्चन भेदः अस्ति तत् मतिशब्दस्य अध्ययनकाले ज्ञायते एकसंज्ञाधिकारात् सिद्धे शेषग्रहणं स्पष्टार्थम् इदं सूत्रम् एकसंज्ञाधिकारे वर्तते शेषोघ्यसखि इति तस्मिन्नेवाधिकारे नदीसंज्ञाविधायकं सूत्रमपि अस्ति अतः एकस्य एका एव संज्ञा भवति आ कडारात् एका संज्ञा एकस्य एका एव संज्ञा अतः शेषपदं किमर्थं शेषपदाभावेपि एका एव संज्ञा खलु भवति अनदीसंज्ञौ इति न वक्तव्यं विरोधे प्राप्ते नदीसंज्ञायाः घिसंज्ञायाश्च विरोधे प्राप्ते विरोधः एकसंज्ञाधिकारस्थत्वात् सिद्ध्यति प्राप्ते घिसंज्ञा एव भवति अतः शेषग्रहणं किमर्थं स्पष्टार्थम् इत्युक्तम् ह्रस्वौ किं ह्रस्वे वर्णौ ह्रस्वौ यौ इवर्णो वर्णौ इति वर्तते वृत्तौ ह्रस्वः इति किमर्थम् उक्तं दीर्घः चेत् तदा घिसंज्ञा न भवति उदाहरणार्थं वातप्रमी शब्दः ईकारान्तः पुल्लिङ्गः वातप्रमी शब्दः अयं दीर्घः अत्र दीर्घः इकारः वर्तते इति कारणेन घिसंज्ञा नास्ति
अतः तस् रूपभेदः भवति अग्रे ज्ञायते कथं परिवर्तनम् इति यू किम् इकारान्तस्य उकारान्तस्य विषये एव घिसंज्ञा इत्युक्तं किमर्थम् इति चेत् ऋकारान्तः शब्दः चेत् घिसंज्ञा न भवति उदाहरणार्थं मातृशब्दः ऋकारान्तः अतः तस्य घिसंज्ञा न भवति इकारान्तस्य उकारान्तस्य एव घिसंज्ञा एवञ्च किं सिद्धं हरिशब्दस्य घिसंज्ञा अस्ति अनेन सूत्रेण अतः घिसंज्ञानिमित्तकं कार्यम् अग्रिमं प्रवर्तते किं तत् आङो न अस्त्रियाम् आङो नास्त्रियाम् इति सूत्रं कः अर्थः घेः परस्य आङः न स्यात् अस्त्रियाम् घेः परस्य इदानीं हरिशब्दस्य घिसंज्ञा अस्ति घेः परस्य आङः आङः इति किमर्थं प्रयुक्तम् अत्र टा इति खलु प्रत्ययः इति चेत् आङ् इति टा प्रत्ययस्य विषये प्राचीनानां संज्ञा प्राचीनाः पाणिनेः अपेक्षया प्राचीनाः आङ् इति व्यवहारं कुर्वन्ति स्म अतः प्राचां संज्ञा इयं सा संज्ञा पाणिनिनापि स्वीकृता अस्ति एवञ्च आङ् इत्यस्य टा इत्यर्थः टा प्रत्ययः इत्यर्थः तस्मात् किं भवति अत्र आङः न इत्यादेशः एवञ्च हरि आ नादेशे कृते हरि न इदानीं हरिशब्दे रेफः अस्ति अतः नकारस्य णत्वं हरिणा अस्तु केः परस्य आङः न स्यात् अस्त्रिया स्त्रीलिङ्गे अयम् आदेशः न भवति अतः एव मत्या इति रूपं मतिशब्दस्य मतिना इति रूपं न भवति आङ् इति टा संज्ञा प्राचां हरिणा अस्त्रियां किं मत्या अस्त्रियाम् इति किमर्थम् उक्तं मत्या इत्यत्र नादेशः नास्ति अग्रे हरिणा हरिभ्यां हरिभिः विशेषः नास्ति चतुर्थी हरि ङे इति स्थिते हरि ए इदानीम् अग्रिमं सूत्रं घेर् ङिति घिसंज्ञकस्य ङिति सुपि गुणः स्यात् ङे इति ङित् सुप्रत्ययः तस्मिन् परे घिसंज्ञकस्य गुणः हरिशब्दस्य घिसंज्ञा अस्ति अतः गुणः भवति एवञ्च इकारस्य एकारः गुणे कृते हरे ए एचोयवायावः हरयु ए हरये अस्तु हरये हरिभ्यां हरिभ्यः आङ् इति उपसर्गः अपि अस्ति किल इति प्रश्नः उपसर्गः अस्ति किन्तु अत्र आङ् इति टा इत्यस्य संज्ञा यतः घेः परस्य आङः इति उक्तं घेः परः उपसर्गः भवितुं नार्हति एवञ्च प्रत्ययः एव भवेत् अस्तु अत्र घेः किं सख्ये घिसंज्ञकस्य ङिति सुपि गुणः इत्युक्तं घिसंज्ञा नास्ति चेत् गुणः न भवति उदाहरणार्थं सखिशब्दस्य घिसंज्ञा नास्ति अतः गुणः न भवति यण्सन्धिः सख्ये ङिति किं ङिति परे एव इत्युक्तं हरिभ्यां भ्याम् इति ङित् प्रत्ययः न अतः गुणः न भवति हरिभ्यां सुपि किं पट्वी पट्वी इत्यत्र पटु शब्दात् ङि इति प्रत्ययः अयं ङित् तथापि अयं सुप्रत्ययः न स्त्री प्रत्ययः अतः अत्र गुणः न भवति यण्सन्धिः पट्वी एवं घेर् ङिति इति गुणे कृते
कुत्र इदानीं चतुर्थी समाप्ता हरये हरिभ्यां हरिभ्यः पंचमी हरि अस घेर् ङिति ङिति सुपि गुणः ङस् प्रत्ययः ङित् अतः गुणे कृते हरे अस हरे अस् इति स्थिते अग्रिमं सूत्रं ङसि ङसोश्च एङः ङसि ङसोः अतिपरे पूर्वरूपम् एकादेशः स्यात् अत्र हरे इति एङ वर्तते एङः ङसि ङसोः अर्थात् पंचमे एकवचनस्य षष्ठे एकवचनस्य च प्रत्यये परे ङसि ङसोः अकारे परे पूर्वरूपम् एकादेशः पूर्वरूपं किम् एकारः स एव द्वयोः वर्णयोः स्थाने अपि भवति अतः हरे अस् हरेस् एकारः एव एकारस्य अकारस्य च स्थाने हरेस् ततः परं सदशोरुः रुत्वं विसर्गः हरेः हरेः हरिभ्यां हरिभ्यः षष्ठी विभक्तिः पुनः प्रक्रिया समाना अस् प्रत्ययः गुणः ङसि ङसोश्च इत्यनेन पूर्वरूपं हरेः हरेः हर्योः हरि ओस् अत्र किमपि कार्यं नास्ति यण् सन्धिः हर्योः हरीणां हरि आम् पूर्वं रामशब्दे यथा प्रक्रिया कृता तद्वदेव हरि आम् ह्रस्वनद्यापो नुट् इत्यनेन नुडागमः हरि नाम नाम नामी इत्यनेन दीर्घः हरीनाम् अट्कुप्वाङ्नुं व्यवायेपि इति सूत्रेण णत्वं हरीणाम् अस्तु एवञ्च हरेः प्रश्नः अस्ति वा अत्र एकारस्य एकारः कथम् आगतम् तत्र सूत्रम् अस्ति ङसि ङसोश्च सूत्रं पूर्वस्मिन् पृष्ठे आसीत् वृत्तिः अस्मिन् पृष्ठे अस्ति ङसि ङसोश्च इति पूर्वरूपविधायकं सूत्रम् अनेन सूत्रेण एकारस्य अकारस्य च स्थाने एकारः एव आदिश्यते पूर्वरूपम् एकारः स एव आदिश्यते गुणे कृते हरि इत्यस्ति गुणे कृते एकारः लभ्यते एकारः द्वयोः वर्णयोः स्थाने आदिश्यते ङसि ङसोश्च इत्यनेन अस्तु अग्रे सप्तमी एकवचनं हरि ङि इति प्रत्ययः हरि इ इति स्थिते अत्र सूत्रमस्ति अच्छघेः इदुद्भ्याम् उत्तरस्य ङेः औत् स्यात् घेः अन्तादेशश्च अकारः अनेन सूत्रेण कार्यद्वयं विधीयते किं तत् प्रथमम् इदुद्भ्याम् उत्तरस्य ङेः औत् इत् ह्रस्वः इकारः अथवा उत् ह्रस्वः उकारः तस्मात् परस्य ङेः औत् औत् इति आदेशः अर्थात् हरि ङेः औत् चेत् इकारस्य स्थाने औ इति आदेशः भवति इदम् एकं कार्यं द्वितीयं किं घेः अन्तादेशश्च अकारः यस्य घिसंज्ञा अस्ति तस्य अकारः आदिश्यते हरि इत्यस्ति हरिशब्दस्य घिसंज्ञा वर्तते तस्य स्थाने तस्य अन्त्यस्य वर्णस्य स्थाने अकारादेशः अर्थात हरि इत्यस्ति अन्त्यस्य स्थाने अकारादेशे कृते हर इति भवति कार्यद्वयम् अनेन सूत्रेण इकारस्य प्रत्ययस्य स्थाने औ इति आदेशः घेः इकारस्य अकारादेशः इकारः अथवा उकारः यः कोऽपि वर्णः भवतु तस्य स्थाने अकारादेशः एवञ्च हर औ इति जातम् अनेन सूत्रेण ततः वृद्धिसन्धिः हरौ अस्तु हरौ हरियोः हरिसु आदेशप्रत्ययोः इत्यनेन षत्वं हरिषु
एवं श्रीपति अग्नि कव्यादयः श्रीपति शब्दः अग्नि शब्दः अग्निः अग्नि अग्नयः कवि शब्दः कवि कविः कवि कवयः सर्वेपि ह्रस्वैकारान्ताः एवमेव रूपाणि प्राप्नुवन्ति इति इकारान्तः पुल्लिङ्गः रामशब्दः अग्रिमः इकारान्तः पुल्लिङ्गः सखी शब्दः तस्य प्रक्रियाम् अग्रिमे पाठे पश्यामः अस्तु तत्र पुनः बहूनि सूत्राणि सन्ति सखी शब्दस्य विषये अतः अग्रिमे पाठे एव चिन्तयामः प्रश्नः वर्तते वा प्रश्नः अस्ति वा मङ्गलम् मुनित्रयं नमस्कृत्य तदुक्ते परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते।